उद्यन्नत्य विवस्वान् आरोहन्नुत्तरां दिवं देवः हृद्रोगं मम सूर्यो हरिमाणं चासु नाशयतु निमिषार्धेनैकेन द्वे च शते द्वे सहस्रे द्वे क्रममाणयोजनानां नमोऽस्तु तेन कर्मज्ञानखदशकं मनश्च जीव विश्वसर्गाय द्वादशधायो विचरति सद्वादशमूर्तिरस्तु मोदाय त्वं हि यजूरुक्सामः त्वमागमस्त्वं वषट्कारः त्वं विश्वं त्वं हंसः त्वं भानोपरमहंसश्च शिवरूपाद् ज्ञानमहं त्वत्तो मुक्तिं जनार्दनाकारात्सिखिरूपादैश्वर्यं त्वत्तश्चारोग्यमिच्छामि त्वचिदोषादृसिदोषाः हृदि दोषा येऽखिलेन्द्रियजदोषाः तान्पूषाः तदोषः किञ्चिद्रोषाग्निनादहतु धर्मार्तकाममोक्षप्रतिरोधानुकृतापवेगकरान् बन्दीकृतेन्द्रियगणान् गदान्विखण्डयतु चण्डांसुः येन विनेदं तिमिरम् जगदेत्यग्रसति चरमचरमखिलम् द्रुतबोधं तं नलिनी भर्तारं हर्तारमापदा यस्य सहस्राभीषोरभीषु लेशो भासयति नक्तमखिलं भेदयतु विपद्गणानरुणः तिमिरमिव नेत्रतिमिरं पटलमिवा नः कासमिवाधिनिकायं कालपितारोगयुक्ततां हरतात् वातास्मरी गदार्शस्त्वग्दोषमहोदरप्रमेहांश्च ग्रहणी भगन्धराख्या महती स्त्वं मेरुजोहंसि त्वं माता त्वं शरणं त्वं धाता त्वं धनं त्वमाचार्यः त्वं त्राता त्वं हर्ता विपदामर्कप्रसीद मम भानो इत्यार्याद्वादशकं साम्बस्य पुरोनभस्तलात्पतितं पठतां भाग्यसमृद्धिः समस्तरोगक्षयश्च स्यात् इति श्रीद्वादशार्यासूर्यस्तुतिः